ॐ श्रीगुरुभ्यो नमः। శుభోదయం. ఈరోజు మనము శ్రీమద్ భగవద్గీత 8వ అధ్యాయం అక్షర పరబ్రహ్మ యోగం నుండి 12వ శ్లోకం నేర్చుకుందాము. సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్న్యాధాయాత్మనః ప్రాణమాస్థితో యోగధారణాం. సర్వేంద్రియములను నిగ్రహించి మనస్సుని హృదయస్థానము యందే నిలిపి ప్రాణములను మూర్ధస్థానమునందు స్థిరమునర్చి ఏకాగ్రతతో యోగ ధ్యానములో స్థితుడై ఉండవలెను. సర్వద్వారాణి सर्वद्वाराणि సంయమ్య संयम्य సర్వద్వారాణి సంయమ్య सर्वद्वाराणि संयम्य మనో मनो హృది हृदि నిరుధ్య निरुध्य చ च మనోహృది నిరుధ్య చ मनो हृदि निरुध्य च సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च మూర్ధ్న్యాధాయాత్మనః मूर्ध्न्याधायात्मनः ప్రాణం प्राणं మూర్ధ్న్యాధాయాత్మనః ప్రాణం मूर्ध्न्याधायात्मनः प्राणम् ఆస్థితో आस्थितो యోగధారణాం योगधारणाम् ఆస్థితో యోగధారణాం आस्थितो योगधारणाम् మూర్ధ్న్యాధాయాత్మనః ప్రాణమాస్థితో యోగధారణాం मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम् సర్వద్వారాణి सर्वद्वाराणि సంయమ్య संयम्य సర్వద్వారాణి సంయమ్య सर्वद्वाराणि संयम्य మనో मनो హృది हृदि నిరుధ్య निरुध्य చ च మనోహృది నిరుధ్య చ मनो हृदि निरुध्य च సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च మూర్ధ్న్యాధాయాత్మనః मूर्ध्न्याधायात्मनः ప్రాణం प्राणं మూర్ధ్న్యాధాయాత్మనః ప్రాణం मूर्ध्न्याधायात्मनः प्राणम् ఆస్థితో आस्थितो యోగధారణాం योगधारणाम् ఆస్థితో యోగధారణాం आस्थितो योगधारणाम् మూర్ధ్న్యాధాయాత్మనః ప్రాణమాస్థితో యోగధారణాం मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम् సర్వద్వారాణి సంయమ్య सर्वद्वाराणि संयम्य మనోహృది నిరుధ్య చ मनो हृदि निरुध्य च సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च మూర్ధ్న్యాధాయాత్మనః ప్రాణం मूर्ध्न्याधायात्मनः प्राणम् ఆస్థితో యోగధారణాం आस्थितो योगधारणाम् మూర్ధ్న్యాధాయాత్మనః ప్రాణం ఆస్థితో యోగధారణాం मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम् సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च। मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च। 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 मूर्ध्न्याधायात्मनः प्राणमास्थितो योगधारणाम्। सर्वं श्रीकृष्णार्पणमस्तु।